देवी माहात्म्य श्लोक जपः। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम्। रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या। भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत्। नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोदत दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्ति विनम्रमूर्तिभिः। ॐ श्रीमात्रे नमः। श्री दुर्गा सप्तश्लोकी जपः। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। पलाताकृष्य मोहाय महामाया प्रयच्छति। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। पलाताकृष्य मोहाय महामाया प्रयच्छति। ज्ञानिनामपि चेतांसि देवी भगवती हि सा। पलाताकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां तथासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सतार्द्रचित्ता। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां तथासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां तथासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सतार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तु ते। शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तु ते। शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते। भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु ते। रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। ॐ श्रीमात्रे नमः। अथ अपराधक्षमापनस्तोत्रम्। अपराधसहस्राणि क्रियन्तेऽहर्निशं मया दासोऽयम् इति मां मत्वा क्षमस्व परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। गुह्यादिगुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपम् सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। इति अपराधक्षमापनस्तोत्रं समाप्तम्। आपदुन्मूलन श्री दुर्गा स्तोत्रम्। लक्ष्मीशे योगनिद्रां प्रभजति भुजगाधीशतल्पे सदर्पा उत्पन्नौ दानवौ तच्छ्रवणमलमयाङ्गौ मधुं कैटभं च दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीम् दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। युद्धे निर्जित्य दैत्यस्त्रिभुवनमखिलं यस्तदीयेषु धिष्ण्येष्वास्थाय स्वान् विधेयान् स्वयमगमदसौ शक्रतां विक्रमेण तं सामात्याप्तमित्रं महिषमपि निहत्यास्य मूर्धाधिरूढाम् दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। विश्वोत्पत्तिप्रनाशस्थितिविहृतिपरे देवि घोरामरारी त्रासाद्रातुं कुलं नः पुनरपि च महासङ्कटेष्वीदृशेषु आविर्भूयाः पुरस्तात् इति चरणमत्सर्वगीर्वाणवर्गाम् दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। हन्तुं शुम्भं निशुम्भं विबुधगणनुतां हेमडोलां हिमाद्रावारूढां व्यूढदर्पान् युधि विहतवतीं धूम्रदृक्चण्डमुण्डान् चामुण्डाख्यां दधानाम् उपशमितमहारक्तबीजोपसर्गाम् दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। ब्रह्मेश स्कन्दनारायण। किटिनरसिंहेन्द्र शक्तिस्वभृत्या कृत्वा हत्वा निशुम्भं जितविबुधघनं त्रासिता शेषलोकम् एकीभूयाथ शुम्भं रणशिरसि निहत्या स्थिता माथ खड्गाम् दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। उत्पन्नानन्दजेति स्वयमवनितले शुम्भमन्यं निशुम्भम् भ्रामर्याख्यारुणाख्या पुनरपि जननी दुर्गमाख्यं निहन्तुम् भीमा शाकम्भरीति त्रुटितरिपुभटां रक्तदन्तेति जातां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रैगुण्यानां गुणानाम् अनुसरणकलाकेलिनानावतारैः त्रैलोक्यत्राणशीलां धनुजकुलवनवह्निलीलां सलीलां देवीं सच्चिन्मयीं तां वितरितविनमत्सत्त्रिवर्गापवर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। सिंहारूढां त्रिनेत्रीं करतलविलसच्छङ्खचक्रासिरम्यां भक्ताभीष्टप्रदात्रीं रिपुमथनकरीं सर्वलोकैकवन्द्यां सर्वालङ्कारयुक्तां शशियुतमकुटां श्यामलाङ्गीं कृशाङ्गीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। त्रायस्व स्वामिनीति त्रिभुवनजननी प्रार्थना त्वय्यपार्था पाल्यन्तेऽभ्यर्थनायां भगवति शिशवः किं त्वनन्या जनन्याः तत्तुभ्यं स्यान्नमस्येत्यवनत विबुधाह्लादिवीक्षा विसर्गां दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। एतं सन्तः पठन्तु स्तवमखिलविपञ्जालतूलानलाभम् हृन्मोहध्वान्तभानु प्रतितमखिलसङ्कल्पकल्पद्रुकल्पम् दौर्गं दौर्गत्य घोरा तपतु हि नकरप्रख्यमंहो गजेन्द्र श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्ष्यप्रभावम्। इति आपदुन्मूलन श्रीदुर्गास्तोत्रं समाप्तम्। अथ प्रणाममन्त्राः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तु ते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तु ते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्।